ओम नमः शिवाय। जय शिव शंकर, हर हर महादेव। बड़े ही भाग्यशाली और किस्मत के धनी होते हैं वे शिवभक्त जो इस प्रकार से परम कल्याणकारी और अत्यंत ही चमत्कारी शिव स्तोत्र को श्रवण करते हैं। अरबों जन्मों के खरबों पुण्य जब एक साथ जागृत होकर के अंकुरित होते हैं तभी ऐसे स्तोत्र का श्रवण व्यक्ति के भाग्य में आता है और भगवान शिव भक्ति की ओर आकर्षण होता है। ऐसे दिव्य चमत्कारी स्तोत्र का श्रवण भूल कर भी ना छोड़ें, अंत तक शिवमय होकर के श्रवण करें। देव और दानव दोनों ही एक ईश्वर की एक साथ में स्तुति करें तो निसंदेह समझ लेना चाहिए कि ये महाकाल शिव की स्तुति कर रहे हैं। भगवान शिव जब कृपा करते हैं ना तो विश्व के समस्त प्राणी, चाहे वह असुर हो, देवता हो या मानव हो, सभी समान रूप से लाभ प्राप्त करते हैं। देव और दानव दोनों के द्वारा की गई यह चमत्कारी स्तुति का वर्णन श्री मत्स्य पुराण के 25वें अध्याय में मिलता है। यह अध्याय क्षीरोदमथ वर्णनों के नाम से प्रसिद्ध है। इस स्तुति के नित्य श्रवण से व्यक्ति भगवान शिव की भक्ति और उनके आशीर्वादों के अत्यंत निकट पहुंच जाता है। ऐसे ही दिव्य और कल्याणकारी स्तोत्र हम आपके लिए लेकर आते रहते हैं, इसलिए हमारे इस चैनल के लिए सब्सक्राइब अवश्य करें। वीडियो यदि पसंद आए तो दिल से लाइक करें और कमेंट में ओम नमः शिवाय लिखना बिल्कुल भी ना भूलें। आइए श्रवण करते हैं। ओम श्री देवदानव कृतं शिव स्तोत्रम्। देवदानव ऊचुः नमस्तुभ्यं विरूपाक्ष सर्वतोऽनन्तचक्षुषे नमः पिनाकहस्ताय वज्रहस्ताय धन्विने नमस्त्रिशूलहस्ताय दण्डहस्ताय धूर्जटे नमस्त्रैलोक्यनाथाय भूतग्रामशरीरिणे नमः सुरारिहन्त्रे च सोमाग्न्यर्काग्निचक्षुषे ब्रह्मणे चैव रुद्राय नमस्ते विष्णुरूपिणे ब्रह्मणे वेदरूपाय नमस्ते देवरूपिणे सांख्ययोगाय भूतानां नमस्ते संभवाय ते मन्मथाङ्गविनाशाय नमः कालक्षयङ्कर रंगसे देवदेवाय नमस्ते वसुरेतसे एकवीराय सर्वाय नमः पिङ्गकपर्दिने उमाभर्त्रे नमस्तुभ्यं यज्ञत्रिपुरघातिने शुद्धबोधप्रबुद्धाय मुक्तकैवल्यरूपिणे लोकत्रयविधात्रे च वर्णेन्द्राग्निरूपिणे ऋग्यजुसामवेदाय पुरुषायेश्वराय च अग्राय चैव चोग्राय विप्राय श्रुतिचक्षुषे रजसे चैव सत्त्वाय तमसे स्थितमितात्मने अनित्यनित्यभासाय नमो नित्यचरात्मने व्यक्ताय चैवा व्यक्ताय व्यक्ताव्यक्तात्मने नमः भक्तानामार्तिनाशाय प्रियनारायणाय च उमाप्रियाय सर्वाय नन्दिवक्त्राञ्चिताय वै ऋतुमन्वन्तकल्पाय पक्षमासदिनात्मने नानारूपाय मुण्डाय वरूथपृथुदण्डिने नमः कपालहस्ताय दिग्वासाय शिखण्डिने धन्विने रथिने चैव यतये ब्रह्मचारिणे इत्येवमादिचरितैः स्तुतं तुभ्यं नमो नमः। देवदानव ऊचुः नमस्तुभ्यं विरूपाक्ष सर्वतोऽनन्तचक्षुषे नमः पिनाकहस्ताय वज्रहस्ताय धन्विने नमस्त्रिशूलहस्ताय दण्डहस्ताय धूर्जटे नमस्त्रैलोक्यनाथाय भूतग्रामशरीरिणे नमः सुरारिहन्त्रे च सोमाग्न्यर्काग्निचक्षुषे ब्रह्मणे चैव रुद्राय नमस्ते विष्णुरूपिणे ब्रह्मणे वेदरूपाय नमस्ते देवरूपिणे सांख्ययोगाय भूतानां नमस्ते संभवाय ते। मन्मथाङ्गविनाशाय नमः कालक्षयङ्कर। रङ्गसे देवदेवाय नमस्ते वसुरेतसे। एकवीराय सर्वाय नमः पिङ्गकपर्दिने। उमाभर्त्रे नमस्तुभ्यं यज्ञत्रिपुरघातिने। शुद्धबोधप्रबुद्धाय मुक्तकैवल्यरूपिणे। लोकत्रयविधात्रे च वर्णेन्द्राग्निरूपिणे। ऋग्यजुसामवेदाय पुरुषायेश्वराय च अग्राय चैव चोग्राय विप्राय श्रुतिचक्षुषे। रजसे चैव सत्त्वाय तमसे स्थितमितात्मने। अनित्यनित्यभासाय नमो नित्यचरात्मने। व्यक्ताय चैवा व्यक्ताय व्यक्ताव्यक्तात्मने नमः। भक्तानामार्तिनाशाय प्रियनारायणाय च। उमाप्रियाय सर्वाय नन्दिवक्त्राञ्चिताय वै। ऋतुमन्वन्तकल्पाय पक्षमासदिनात्मने। नानारूपाय मुण्डाय वरूथपृथुदण्डिने। नमः कपालहस्ताय दिग्वासाय शिखण्डिने। धन्विने रथिने चैव यतये ब्रह्मचारिणे। इत्येवमादिचरितैः स्तुतं तुभ्यं नमो नमः। देवदानव ऊचुः नमस्तुभ्यं विरूपाक्ष सर्वतोऽनन्तचक्षुषे। नमः पिनाकहस्ताय वज्रहस्ताय धन्विने। नमस्त्रिशूलहस्ताय दण्डहस्ताय धूर्जटे। नमस्त्रैलोक्यनाथाय भूतग्रामशरीरिणे। नमः सुरारिहन्त्रे च सोमाग्न्यर्काग्निचक्षुषे। ब्रह्मणे चैव रुद्राय नमस्ते विष्णुरूपिणे। ब्रह्मणे वेदरूपाय नमस्ते देवरूपिणे। साङ्ख्ययोगाय भूतानां नमस्ते सम्भवाय ते। मन्मथाङ्गविनाशाय नमः कालक्षयङ्कर। रङ्गसे देवदेवाय नमस्ते वसुरेतसे। एकवीराय सर्वाय नमः पिङ्गकपर्दिने। उमाभर्त्रे नमस्तुभ्यं यज्ञत्रिपुरघातिने। शुद्धबोधप्रबुद्धाय मुक्तकैवल्यरूपिणे। लोकत्रयविधात्रे च वर्णेन्द्राग्निरूपिणे। ऋग्यजुसामवेदाय पुरुषायेश्वराय च अग्राय चैव चोग्राय विप्राय श्रुतिचक्षुषे। रजसे चैव सत्त्वाय तमसे स्थितमितात्मने। अनित्यनित्यभासाय नमो नित्यचरात्मने। व्यक्ताय चैवा व्यक्ताय व्यक्ताव्यक्तात्मने नमः। भक्तानामार्तिनाशाय प्रियनारायणाय च। उमाप्रियाय सर्वाय नन्दिवक्त्राञ्चिताय वै। ऋतुमन्वन्तकल्पाय पक्षमासदिनात्मने। नानारूपाय मुण्डाय वरूथपृथुदण्डिने। नमः कपालहस्ताय दिग्वासाय शिखण्डिने। धन्विने रथिने चैव यतये ब्रह्मचारिणे। इत्येवमादिचरितैः स्तुतं तुभ्यं नमो नमः। देवदानव ऊचुः नमस्तुभ्यं विरूपाक्ष सर्वतोऽनन्तचक्षुषे। नमः पिनाकहस्ताय वज्रहस्ताय धन्विने। नमस्त्रिशूलहस्ताय दण्डहस्ताय धूर्जटे। नमस्त्रैलोक्यनाथाय भूतग्रामशरीरिणे। नमः सुरारिहन्त्रे च सोमाग्न्यर्काग्निचक्षुषे। ब्रह्मणे चैव रुद्राय नमस्ते विष्णुरूपिणे। ब्रह्मणे वेदरूपाय नमस्ते देवरूपिणे। साङ्ख्ययोगाय भूतानां नमस्ते सम्भवाय ते। मन्मथाङ्गविनाशाय नमः कालक्षयङ्कर। रंहसे देवदेवाय नमस्ते वसुरेतसे। एकवीराय सर्वाय नमः पिङ्गकपर्दिने। उमाभर्त्रे नमस्तुभ्यं यज्ञत्रिपुरघातिने। शुद्धबोधप्रबुद्धाय मुक्तकैवल्यरूपिणे। लोकत्रयविधात्रे च वर्णेन्द्राग्निरूपिणे। ऋग्यजुसामवेदाय पुरुषायेश्वराय च अग्राय चैव चोग्राय विप्राय श्रुतिचक्षुषे। रजसे चैव सत्त्वाय तमसे स्थितमितात्मने। अनित्यनित्यभासाय नमो नित्यचरात्मने। व्यक्ताय चैवा व्यक्ताय व्यक्ताव्यक्तात्मने नमः। भक्तानामार्तिनाशाय प्रियनारायणाय च। उमाप्रियाय सर्वाय नन्दिवक्त्राञ्चिताय वै। ऋतुमन्वन्तकल्पाय पक्षमासदिनात्मने। नानारूपाय मुण्डाय वरूथपृथुदण्डिने। नमः कपालहस्ताय दिग्वासाय शिखण्डिने। धन्विने रथिने चैव यतये ब्रह्मचारिणे। इत्येवमादिचरितैः स्तुतं तुभ्यं नमो नमः। देवदानव ऊचुः नमस्तुभ्यं विरूपाक्ष सर्वतोऽनन्तचक्षुषे। नमः पिनाकहस्ताय वज्रहस्ताय धन्विने। नमस्त्रिशूलहस्ताय दण्डहस्ताय धूर्जटे। नमस्त्रैलोक्यनाथाय भूतग्रामशरीरिणे। नमः सुरारिहन्त्रे च सोमाग्न्यर्काग्निचक्षुषे। ब्रह्मणे चैव रुद्राय नमस्ते विष्णुरूपिणे। ब्रह्मणे वेदरूपाय नमस्ते देवरूपिणे। साङ्ख्ययोगाय भूतानां नमस्ते सम्भवाय ते। मन्मथाङ्गविनाशाय नमः कालक्षयङ्कर। रंहसे देवदेवाय नमस्ते वसुरेतसे। एकवीराय सर्वाय नमः पिङ्गकपर्दिने। उमाभर्त्रे नमस्तुभ्यं यज्ञत्रिपुरघातिने। शुद्धबोधप्रबुद्धाय मुक्तकैवल्यरूपिणे। लोकत्रयविधात्रे च वर्णेन्द्राग्निरूपिणे। ऋग्यजुसामवेदाय पुरुषायेश्वराय च अग्राय चैव चोग्राय विप्राय श्रुतिचक्षुषे। रजसे चैव सत्त्वाय तमसे स्थितमितात्मने। अनित्यनित्यभासाय नमो नित्यचरात्मने। व्यक्ताय चैवा व्यक्ताय व्यक्ताव्यक्तात्मने नमः। भक्तानामार्तिनाशाय प्रियनारायणाय च। उमाप्रियाय सर्वाय नन्दिवक्त्राञ्चिताय वै। ऋतुमन्वन्तकल्पाय पक्षमासदिनात्मने। नानारूपाय मुण्डाय वरूथपृथुदण्डिने। नमः कपालहस्ताय दिग्वासाय शिखण्डिने। धन्विने रथिने चैव यतये ब्रह्मचारिणे। इत्येवमादिचरितैः स्तुतं तुभ्यं नमो नमः। देवदानव ऊचुः नमस्तुभ्यं विरूपाक्ष सर्वतोऽनन्तचक्षुषे। नमः पिनाकहस्ताय वज्रहस्ताय धन्विने। नमस्त्रिशूलहस्ताय दण्डहस्ताय धूर्जटे। नमस्त्रैलोक्यनाथाय भूतग्रामशरीरिणे। नमः सुरारिहन्त्रे च सोमाग्न्यर्काग्निचक्षुषे। ब्रह्मणे चैव रुद्राय नमस्ते विष्णुरूपिणे। ब्रह्मणे वेदरूपाय नमस्ते देवरूपिणे। साङ्ख्ययोगाय भूतानां नमस्ते सम्भवाय ते। मन्मथाङ्गविनाशाय नमः कालक्षयङ्कर। रंगसे देवदेवाय नमस्ते वसुरेतसे। एकवीराय सर्वाय नमः पिङ्गकपर्दिने। उमाभर्त्रे नमस्तुभ्यं यज्ञत्रिपुरघातिने। शुद्धबोधप्रबुद्धाय मुक्तकैवल्यरूपिणे। लोकत्रयविधात्रे च वर्णेन्द्राग्निरूपिणे। ऋग्यजुसामवेदाय पुरुषायेश्वराय च अग्राय चैव चोग्राय विप्राय श्रुतिचक्षुषे। रजसे चैव सत्त्वाय तमसे स्थितमितात्मने। अनित्यनित्यभासाय नमो नित्यचरात्मने। व्यक्ताय चैवा व्यक्ताय व्यक्ताव्यक्तात्मने नमः। भक्तानामार्तिनाशाय प्रियनारायणाय च। उमाप्रियाय सर्वाय नन्दिवक्त्राञ्चिताय वै। ऋतुमन्वन्तकल्पाय पक्षमासदिनात्मने। नानारूपाय मुण्डाय वरूथपृथुदण्डिने। नमः कपालहस्ताय दिग्वासाय शिखण्डिने। धन्विने रथिने चैव यतये ब्रह्मचारिणे। इत्येवमादिचरितैः स्तुतं तुभ्यं नमो नमः। देवदानव ऊचुः नमस्तुभ्यं विरूपाक्ष सर्वतोऽनन्तचक्षुषे। नमः पिनाकहस्ताय वज्रहस्ताय धन्विने। नमस्त्रिशूलहस्ताय दण्डहस्ताय धूर्जटे। नमस्त्रैलोक्यनाथाय भूतग्रामशरीरिणे। नमः सुरारिहन्त्रे च सोमाग्न्यर्काग्निचक्षुषे। ब्रह्मणे चैव रुद्राय नमस्ते विष्णुरूपिणे। ब्रह्मणे वेदरूपाय नमस्ते देवरूपिणे। साङ्ख्ययोगाय भूतानां नमस्ते सम्भवाय ते। मन्मथाङ्गविनाशाय नमः कालक्षयङ्कर। रंगसे देवदेवाय नमस्ते वसुरेतसे। एकवीराय सर्वाय नमः पिङ्गकपर्दिने। उमाभर्त्रे नमस्तुभ्यं यज्ञत्रिपुरघातिने। शुद्धबोधप्रबुद्धाय मुक्तकैवल्यरूपिणे। लोकत्रयविधात्रे च वर्णेन्द्राग्निरूपिणे। ऋग्यजुसामवेदाय पुरुषायेश्वराय च अग्राय चैव चोग्राय विप्राय श्रुतिचक्षुषे। रजसे चैव सत्त्वाय तमसे स्थितमितात्मने। अनित्यनित्यभासाय नमो नित्यचरात्मने। व्यक्ताय चैवा व्यक्ताय व्यक्ताव्यक्तात्मने नमः। भक्तानामार्तिनाशाय प्रियनारायणाय च। उमाप्रियाय सर्वाय नन्दिवक्त्राञ्चिताय वै। ऋतुमन्वन्तकल्पाय पक्षमासदिनात्मने। नानारूपाय मुण्डाय वरूथपृथुदण्डिने। नमः कपालहस्ताय दिग्वासाय शिखण्डिने। धन्विने रथिने चैव यतये ब्रह्मचारिणे। इत्येवमादिचरितैः स्तुतं तुभ्यं नमो नमः। देवदानव ऊचुः नमस्तुभ्यं विरूपाक्ष सर्वतोऽनन्तचक्षुषे। नमः पिनाकहस्ताय वज्रहस्ताय धन्विने। नमस्त्रिशूलहस्ताय दण्डहस्ताय धूर्जटे। नमस्त्रैलोक्यनाथाय भूतग्रामशरीरिणे। नमः सुरारिहन्त्रे च सोमाग्न्यर्काग्निचक्षुषे। ब्रह्मणे चैव रुद्राय नमस्ते विष्णुरूपिणे। ब्रह्मणे वेदरूपाय नमस्ते देवरूपिणे। साङ्ख्ययोगाय भूतानां नमस्ते सम्भवाय ते। मन्मथाङ्गविनाशाय नमः कालक्षयङ्कर। रंगसे देवदेवाय नमस्ते वसुरेतसे। एकवीराय सर्वाय नमः पिङ्गकपर्दिने। उमाभर्त्रे नमस्तुभ्यं यज्ञत्रिपुरघातिने। शुद्धबोधप्रबुद्धाय मुक्तकैवल्यरूपिणे। लोकत्रयविधात्रे च वर्णेन्द्राग्निरूपिणे। ऋग्यजुसामवेदाय पुरुषायेश्वराय च अग्राय चैव चोग्राय विप्राय श्रुतिचक्षुषे। रजसे चैव सत्त्वाय तमसे स्थितमितात्मने। अनित्यनित्यभासाय नमो नित्यचरात्मने। व्यक्ताय चैवा व्यक्ताय व्यक्ताव्यक्तात्मने नमः। भक्तानामार्तिनाशाय प्रियनारायणाय च। उमाप्रियाय सर्वाय नन्दिवक्त्राञ्चिताय वै। ऋतुमन्वन्तकल्पाय पक्षमासदिनात्मने। नानारूपाय मुण्डाय वरूथपृथुदण्डिने। नमः कपालहस्ताय दिग्वासाय शिखण्डिने। धन्विने रथिने चैव यतये ब्रह्मचारिणे। इत्येवमादिचरितैः स्तुतं तुभ्यं नमो नमः। देवदानव ऊचुः नमस्तुभ्यं विरूपाक्ष सर्वतोऽनन्तचक्षुषे। नमः पिनाकहस्ताय वज्रहस्ताय धन्विने। नमस्त्रिशूलहस्ताय दण्डहस्ताय धूर्जटे। नमस्त्रैलोक्यनाथाय भूतग्रामशरीरिणे। नमः सुरारिहन्त्रे च सोमाग्न्यर्काग्निचक्षुषे। ब्रह्मणे चैव रुद्राय नमस्ते विष्णुरूपिणे। ब्रह्मणे वेदरूपाय नमस्ते देवरूपिणे। साङ्ख्ययोगाय भूतानां नमस्ते सम्भवाय ते। मन्मथाङ्गविनाशाय नमः कालक्षयङ्कर। रंगसे देवदेवाय नमस्ते वसुरेतसे। एकवीराय सर्वाय नमः पिङ्गकपर्दिने। उमाभर्त्रे नमस्तुभ्यं यज्ञत्रिपुरघातिने। शुद्धबोधप्रबुद्धाय मुक्तकैवल्यरूपिणे। लोकत्रयविधात्रे च वर्णेन्द्राग्निरूपिणे। ऋग्यजुसामवेदाय पुरुषायेश्वराय च अग्राय चैव चोग्राय विप्राय श्रुतिचक्षुषे। रजसे चैव सत्त्वाय तमसे स्थितमितात्मने। अनित्यनित्यभासाय नमो नित्यचरात्मने। व्यक्ताय चैवा व्यक्ताय व्यक्ताव्यक्तात्मने नमः। भक्तानामार्तिनाशाय प्रियनारायणाय च। उमाप्रियाय सर्वाय नन्दिवक्त्राञ्चिताय वै। ऋतुमन्वन्तकल्पाय पक्षमासदिनात्मने। नानारूपाय मुण्डाय वरूथपृथुदण्डिने। नमः कपालहस्ताय दिग्वासाय शिखण्डिने। धन्विने रथिने चैव यतये ब्रह्मचारिणे। इत्येवमादिचरितैः स्तुतं तुभ्यं नमो नमः। देवदानव ऊचुः नमस्तुभ्यं विरूपाक्ष सर्वतोऽनन्तचक्षुषे। नमः पिनाकहस्ताय वज्रहस्ताय धन्विने। नमस्त्रिशूलहस्ताय दण्डहस्ताय धूर्जटे। नमस्त्रैलोक्यनाथाय भूतग्रामशरीरिणे। नमः सुरारिहन्त्रे च सोमाग्न्यर्काग्निचक्षुषे। ब्रह्मणे चैव रुद्राय नमस्ते विष्णुरूपिणे। ब्रह्मणे वेदरूपाय नमस्ते देवरूपिणे। साङ्ख्ययोगाय भूतानां नमस्ते सम्भवाय ते। मन्मथाङ्गविनाशाय नमः कालक्षयङ्कर। रंहसे देवदेवाय नमस्ते वसुरेतसे। एकवीराय सर्वाय नमः पिङ्गकपर्दिने। उमाभर्त्रे नमस्तुभ्यं यज्ञत्रिपुरघातिने। शुद्धबोधप्रबुद्धाय मुक्तकैवल्यरूपिणे लोकत्रयविधात्रे च वर्णेन्द्राग्निरूपिणे। ऋग्यजुसामवेदाय पुरुषायेश्वराय च अग्राय चैव चोग्राय विप्राय श्रुतिचक्षुषे। रजसे चैव सत्त्वाय तमसे स्थितमितात्मने। अनित्यनित्यभासाय नमो नित्यचरात्मने। व्यक्ताय चैवाव्यक्ताय व्यक्ताव्यक्तात्मने नमः। भक्तानामार्तिनाशाय प्रियनारायणाय च उमाप्रियाय सर्वाय नन्दिवक्त्राञ्चिताय वै। ऋतुमन्वन्तकल्पाय पक्षमासदिनात्मने। नानारूपाय मुण्डाय वरूथपृथुदण्डिने। नमः कपालहस्ताय दिग्वासाय शिखण्डिने। धन्विने रथिने चैव यतये ब्रह्मचारिणे। इत्येवमादिचरितैः स्तुतं तुभ्यं नमो नमः। देवदानव ऊचुः नमस्तुभ्यं विरूपाक्ष सर्वतोऽनन्तचक्षुषे। नमः पिनाकहस्ताय वज्रहस्ताय धन्विने। नमस्त्रिशूलहस्ताय दण्डहस्ताय धूर्जटे। नमस्त्रैलोक्यनाथाय भूतग्रामशरीरिणे। नमः सुरारिहन्त्रे च सोमाग्न्यर्काग्निचक्षुषे। ब्रह्मणे चैव रुद्राय नमस्ते विष्णुरूपिणे। ब्रह्मणे वेदरूपाय नमस्ते देवरूपिणे। साङ्ख्ययोगाय भूतानां नमस्ते सम्भवाय ते। मन्मथाङ्गविनाशाय नमः कालक्षयङ्कर। रंहसे देवदेवाय नमस्ते वसुरेतसे। एकवीराय सर्वाय नमः पिङ्गकपर्दिने। उमाभर्त्रे नमस्तुभ्यं यज्ञत्रिपुरघातिने। शुद्धबोधप्रबुद्धाय मुक्तकैवल्यरूपिणे। लोकत्रयविधात्रे च वर्णेन्द्राग्निरूपिणे। ऋग्यजुसामवेदाय पुरुषायेश्वराय च अग्राय चैव चोग्राय विप्राय श्रुतिचक्षुषे। रजसे चैव सत्त्वाय तमसे स्थितमितात्मने। अनित्यनित्यभासाय नमो नित्यचरात्मने। व्यक्ताय चैवाव्यक्ताय व्यक्ताव्यक्तात्मने नमः। भक्तानामार्तिनाशाय प्रियनारायणाय च उमाप्रियाय सर्वाय नन्दिवक्त्राञ्चिताय वै। ऋतुमन्वन्तकल्पाय पक्षमासदिनात्मने। नानारूपाय मुण्डाय वरूथपृथुदण्डिने। नमः कपालहस्ताय दिग्वासाय शिखण्डिने। धन्विने रथिने चैव यतये ब्रह्मचारिणे। इत्येवमादिचरितैः स्तुतं तुभ्यं नमो नमः। देवदानव ऊचुः नमस्तुभ्यं विरूपाक्ष सर्वतोऽनन्तचक्षुषे। नमः पिनाकहस्ताय वज्रहस्ताय धन्विने। नमस्त्रिशूलहस्ताय दण्डहस्ताय धूर्जटे। नमस्त्रैलोक्यनाथाय भूतग्रामशरीरिणे। नमः सुरारिहन्त्रे च सोमाग्न्यर्काग्निचक्षुषे। ब्रह्मणे चैव रुद्राय नमस्ते विष्णुरूपिणे। ब्रह्मणे वेदरूपाय नमस्ते देवरूपिणे। साङ्ख्ययोगाय भूतानां नमस्ते सम्भवाय ते। मन्मथाङ्गविनाशाय नमः कालक्षयङ्कर। रङ्गसे देवदेवाय नमस्ते वसुरेतसे। एकवीराय सर्वाय नमः पिङ्गकपर्दिने। उमाभर्त्रे नमस्तुभ्यं यज्ञत्रिपुरघातिने। शुद्धबोधप्रबुद्धाय मुक्तकैवल्यरूपिणे। लोकत्रयविधात्रे च वर्णेन्द्राग्निरूपिणे। ऋग्यजुसामवेदाय पुरुषायेश्वराय च अग्राय चैव चोग्राय विप्राय श्रुतिचक्षुषे। रजसे चैव सत्त्वाय तमसे स्थितमितात्मने। अनित्यनित्यभासाय नमो नित्यचरात्मने। व्यक्ताय चैवा व्यक्ताय व्यक्ताव्यक्तात्मने नमः। भक्तानामार्तिनाशाय प्रियनारायणाय च। उमाप्रियाय सर्वाय नन्दिवक्त्राञ्चिताय वै। ऋतुमन्वन्तकल्पाय पक्षमासदिनात्मने। नानारूपाय मुण्डाय वरूथपृथुदण्डिने। नमः कपालहस्ताय दिग्वासाय शिखण्डिने। धन्विने रथिने चैव यतये ब्रह्मचारिणे। इत्येवमादिचरितैः स्तुतं तुभ्यं नमो नमः। देवदानव ऊचुः नमस्तुभ्यं विरूपाक्ष सर्वतोऽनन्तचक्षुषे। नमः पिनाकहस्ताय वज्रहस्ताय धन्विने। नमस्त्रिशूलहस्ताय दण्डहस्ताय धूर्जटे। नमस्त्रैलोक्यनाथाय भूतग्रामशरीरिणे। नमः सुरारिहन्त्रे च सोमाग्न्यर्काग्निचक्षुषे। ब्रह्मणे चैव रुद्राय नमस्ते विष्णुरूपिणे। ब्रह्मणे वेदरूपाय नमस्ते देवरूपिणे। साङ्ख्ययोगाय भूतानां नमस्ते सम्भवाय ते। मन्मथाङ्गविनाशाय नमः कालक्षयङ्कर। रङ्गसे देवदेवाय नमस्ते वसुरेतसे। एकवीराय सर्वाय नमः पिङ्गकपर्दिने। उमाभर्त्रे नमस्तुभ्यं यज्ञत्रिपुरघातिने। शुद्धबोधप्रबुद्धाय मुक्तकैवल्यरूपिणे। लोकत्रयविधात्रे च वर्णेन्द्राग्निरूपिणे। ऋग्यजुसामवेदाय पुरुषायेश्वराय च अग्राय चैव चोग्राय विप्राय श्रुतिचक्षुषे। रजसे चैव सत्त्वाय तमसे स्थितमितात्मने। अनित्यनित्यभासाय नमो नित्यचरात्मने। व्यक्ताय चैवा व्यक्ताय व्यक्ताव्यक्तात्मने नमः। भक्तानामार्तिनाशाय प्रियनारायणाय च। उमाप्रियाय सर्वाय नन्दिवक्त्राञ्चिताय वै। ऋतुमन्वन्तकल्पाय पक्षमासदिनात्मने। नानारूपाय मुण्डाय वरूथपृथुदण्डिने। नमः कपालहस्ताय दिग्वासाय शिखण्डिने। धन्विने रथिने चैव यतये ब्रह्मचारिणे। इत्येवमादिचरितैः स्तुतं तुभ्यं नमो नमः। देवदानव ऊचुः नमस्तुभ्यं विरूपाक्ष सर्वतोऽनन्तचक्षुषे। नमः पिनाकहस्ताय वज्रहस्ताय धन्विने। नमस्त्रिशूलहस्ताय दण्डहस्ताय धूर्जटे। नमस्त्रैलोक्यनाथाय भूतग्रामशरीरिणे। नमः सुरारिहन्त्रे च सोमाग्न्यर्काग्निचक्षुषे। ब्रह्मणे चैव रुद्राय नमस्ते विष्णुरूपिणे। ब्रह्मणे वेदरूपाय नमस्ते देवरूपिणे। साङ्ख्ययोगाय भूतानां नमस्ते सम्भवाय ते। मन्मथाङ्गविनाशाय नमः कालक्षयङ्कर। रङ्गसे देवदेवाय नमस्ते वसुरेतसे। एकवीराय सर्वाय नमः पिङ्गकपर्दिने। उमाभर्त्रे नमस्तुभ्यं यज्ञत्रिपुरघातिने। शुद्धबोधप्रबुद्धाय मुक्तकैवल्यरूपिणे। लोकत्रयविधात्रे च वर्णेन्द्राग्निरूपिणे। ऋग्यजुसामवेदाय पुरुषायेश्वराय च अग्राय चैव चोग्राय विप्राय श्रुतिचक्षुषे। रजसे चैव सत्त्वाय तमसे स्थितमितात्मने। अनित्यनित्यभासाय नमो नित्यचरात्मने। व्यक्ताय चैवा व्यक्ताय व्यक्ताव्यक्तात्मने नमः। भक्तानामार्तिनाशाय प्रियनारायणाय च। उमाप्रियाय सर्वाय नन्दिवक्त्राञ्चिताय वै। ऋतुमन्वन्तकल्पाय पक्षमासदिनात्मने। नानारूपाय मुण्डाय वरूथपृथुदण्डिने। नमः कपालहस्ताय दिग्वासाय शिखण्डिने। धन्विने रथिने चैव यतये ब्रह्मचारिणे। इत्येवमादिचरितैः स्तुतं तुभ्यं नमो नमः। देवदानव ऊचुः नमस्तुभ्यं विरूपाक्ष सर्वतोऽनन्तचक्षुषे। नमः पिनाकहस्ताय वज्रहस्ताय धन्विने। नमस्त्रिशूलहस्ताय दण्डहस्ताय धूर्जटे। नमस्त्रैलोक्यनाथाय भूतग्रामशरीरिणे। नमः सुरारिहन्त्रे च सोमाग्न्यर्काग्निचक्षुषे। ब्रह्मणे चैव रुद्राय नमस्ते विष्णुरूपिणे। ब्रह्मणे वेदरूपाय नमस्ते देवरूपिणे। साङ्ख्ययोगाय भूतानां नमस्ते सम्भवाय ते। मन्मथाङ्गविनाशाय नमः कालक्षयङ्कर। रङ्गसे देवदेवाय नमस्ते वसुरेतसे। एकवीराय सर्वाय नमः पिङ्गकपर्दिने। उमाभर्त्रे नमस्तुभ्यं यज्ञत्रिपुरघातिने। शुद्धबोधप्रबुद्धाय मुक्तकैवल्यरूपिणे। लोकत्रयविधात्रे च वर्णेन्द्राग्निरूपिणे। ऋग्यजुसामवेदाय पुरुषायेश्वराय च अग्राय चैव चोग्राय विप्राय श्रुतिचक्षुषे। रजसे चैव सत्त्वाय तमसे स्थितमितात्मने। अनित्यनित्यभासाय नमो नित्यचरात्मने। व्यक्ताय चैवा व्यक्ताय व्यक्ताव्यक्तात्मने नमः। भक्तानामार्तिनाशाय प्रियनारायणाय च। उमाप्रियाय सर्वाय नन्दिवक्त्राञ्चिताय वै। ऋतुमन्वन्तकल्पाय पक्षमासदिनात्मने। नानारूपाय मुण्डाय वरूथपृथुदण्डिने। नमः कपालहस्ताय दिग्वासाय शिखण्डिने। धन्विने रथिने चैव यतये ब्रह्मचारिणे। इत्येवमादिचरितैः स्तुतं तुभ्यं नमो नमः। देवदानव ऊचुः नमस्तुभ्यं विरूपाक्ष सर्वतोऽनन्तचक्षुषे। नमः पिनाकहस्ताय वज्रहस्ताय धन्विने। नमस्त्रिशूलहस्ताय दण्डहस्ताय धूर्जटे। नमस्त्रैलोक्यनाथाय भूतग्रामशरीरिणे। नमः सुरारिहन्त्रे च सोमाग्न्यर्काग्निचक्षुषे। ब्रह्मणे चैव रुद्राय नमस्ते विष्णुरूपिणे। ब्रह्मणे वेदरूपाय नमस्ते देवरूपिणे। साङ्ख्ययोगाय भूतानां नमस्ते सम्भवाय ते। मन्मथाङ्गविनाशाय नमः कालक्षयङ्कर। रङ्गसे देवदेवाय नमस्ते वसुरेतसे। एकवीराय सर्वाय नमः पिङ्गकपर्दिने। उमाभर्त्रे नमस्तुभ्यं यज्ञत्रिपुरघातिने। शुद्धबोधप्रबुद्धाय मुक्तकैवल्यरूपिणे। लोकत्रयविधात्रे च वर्णेन्द्राग्निरूपिणे। ऋग्यजुसामवेदाय पुरुषायेश्वराय च अग्राय चैव चोग्राय विप्राय श्रुतिचक्षुषे। रजसे चैव सत्त्वाय तमसे स्थितमितात्मने। अनित्यनित्यभासाय नमो नित्यचरात्मने। व्यक्ताय चैवाव्यक्ताय व्यक्ताव्यक्तात्मने नमः। भक्तानामार्तिनाशाय प्रियनारायणाय च। उमाप्रियाय सर्वाय नन्दिवक्त्राञ्चिताय वै। ऋतुमन्वन्तकल्पाय पक्षमासदिनात्मने। नानारूपाय मुण्डाय वरूथपृथुदण्डिने। नमः कपालहस्ताय दिग्वासाय शिखण्डिने। धन्विने रथिने चैव यतये ब्रह्मचारिणे। इत्येवमादिचरितैः स्तुतं तुभ्यं नमो नमः। देवदानव ऊचुः नमस्तुभ्यं विरूपाक्ष सर्वतोऽनन्तचक्षुषे। नमः पिनाकहस्ताय वज्रहस्ताय धन्विने। नमस्त्रिशूलहस्ताय दण्डहस्ताय धूर्जटे। नमस्त्रैलोक्यनाथाय भूतग्रामशरीरिणे। नमः सुरारिहन्त्रे च सोमाग्न्यर्काग्निचक्षुषे। ब्रह्मणे चैव रुद्राय नमस्ते विष्णुरूपिणे। ब्रह्मणे वेदरूपाय नमस्ते देवरूपिणे। साङ्ख्ययोगाय भूतानां नमस्ते सम्भवाय ते। मन्मथाङ्गविनाशाय नमः कालक्षयङ्कर। रङ्गसे देवदेवाय नमस्ते वसुरेतसे। एकवीराय सर्वाय नमः पिङ्गकपर्दिने। उमाभर्त्रे नमस्तुभ्यं यज्ञत्रिपुरघातिने। शुद्धबोधप्रबुद्धाय मुक्तकैवल्यरूपिणे। लोकत्रयविधात्रे च वर्णेन्द्राग्निरूपिणे। ऋग्यजुसामवेदाय पुरुषायेश्वराय च अग्राय चैव चोग्राय विप्राय श्रुतिचक्षुषे। रजसे चैव सत्त्वाय तमसे स्थितमितात्मने। अनित्यनित्यभासाय नमो नित्यचरात्मने। व्यक्ताय चैवाव्यक्ताय व्यक्ताव्यक्तात्मने नमः। भक्तानामार्तिनाशाय प्रियनारायणाय च। उमाप्रियाय सर्वाय नन्दिवक्त्राञ्चिताय वै। ऋतुमन्वन्तकल्पाय पक्षमासदिनात्मने। नानारूपाय मुण्डाय वरूथपृथुदण्डिने। नमः कपालहस्ताय दिग्वासाय शिखण्डिने। धन्विने रथिने चैव यतये ब्रह्मचारिणे। इत्येवमादिचरितैः स्तुतं तुभ्यं नमो नमः। देवदानव ऊचुः नमस्तुभ्यं विरूपाक्ष सर्वतोऽनन्तचक्षुषे। नमः पिनाकहस्ताय वज्रहस्ताय धन्विने। नमस्त्रिशूलहस्ताय दण्डहस्ताय धूर्जटे। नमस्त्रैलोक्यनाथाय भूतग्रामशरीरिणे। नमः सुरारिहन्त्रे च सोमाग्न्यर्काग्निचक्षुषे। ब्रह्मणे चैव रुद्राय नमस्ते विष्णुरूपिणे। ब्रह्मणे वेदरूपाय नमस्ते देवरूपिणे। साङ्ख्ययोगाय भूतानां नमस्ते सम्भवाय ते। मन्मथाङ्गविनाशाय नमः कालक्षयङ्कर। रङ्गसे देवदेवाय नमस्ते वसुरेतसे। एकवीराय सर्वाय नमः पिङ्गकपर्दिने उमाभर्त्रे नमस्तुभ्यं यज्ञत्रिपुरघातिने शुद्धबोधप्रबुद्धाय मुक्तकैवल्यरूपिणे लोकत्रयविधात्रे च वर्णेन्द्राग्निरूपिणे ऋग्यजुसामवेदाय पुरुषायेश्वराय च अग्राय चैव चोग्राय विप्राय श्रुतिचक्षुषे रजसे चैव सत्त्वाय तमसे स्थितमितात्मने अनित्यनित्यभासाय नमो नित्यचरात्मने व्यक्ताय चैवाव्यक्ताय व्यक्ताव्यक्तात्मने नमः। भक्तानामार्तिनाशाय प्रियनारायणाय च उमाप्रियाय सर्वाय नन्दिवक्त्राञ्चिताय वै ऋतुमन्वन्तकल्पाय पक्षमासदिनात्मने नानारूपाय मुण्डाय वरूथपृथुदण्डिने नमः कपालहस्ताय दिग्वासाय शिखण्डिने धन्विने रथिने चैव यतये ब्रह्मचारिणे इत्येवमादिचरितैः स्तुतं तुभ्यं नमो नमः। देवदानव ऊचुः नमस्तुभ्यं विरूपाक्ष सर्वतोऽनन्तचक्षुषे नमः पिनाकहस्ताय वज्रहस्ताय धन्विने नमस्त्रिशूलहस्ताय दण्डहस्ताय धूर्जटे नमस्त्रैलोक्यनाथाय भूतग्रामशरीरिणे नमः सुरारिहन्त्रे च सोमाग्न्यर्काग्निचक्षुषे ब्रह्मणे चैव रुद्राय नमस्ते विष्णुरूपिणे ब्रह्मणे वेदरूपाय नमस्ते देवरूपिणे सांख्ययोगाय भूतानां नमस्ते संभवाय ते मन्मथाङ्गविनाशाय नमः कालक्षयङ्कर रङ्गसे देवदेवाय नमस्ते वसुरेतसे एकवीराय सर्वाय नमः पिङ्गकपर्दिने उमाभर्त्रे नमस्तुभ्यं यज्ञत्रिपुरघातिने शुद्धबोधप्रबुद्धाय मुक्तकैवल्यरूपिणे लोकत्रयविधात्रे च वर्णेन्द्राग्निरूपिणे ऋग्यजुसामवेदाय पुरुषायेश्वराय च अग्राय चैव चोग्राय विप्राय श्रुतिचक्षुषे रजसे चैव सत्त्वाय तमसे स्थितमितात्मने अनित्यनित्यभासाय नमो नित्यचरात्मने व्यक्ताय चैवाव्यक्ताय व्यक्ताव्यक्तात्मने नमः। भक्तानामार्तिनाशाय प्रियनारायणाय च उमाप्रियाय सर्वाय नन्दिवक्त्राञ्चिताय वै ऋतुमन्वन्तकल्पाय पक्षमासदिनात्मने नानारूपाय मुण्डाय वरूथपृथुदण्डिने नमः कपालहस्ताय दिग्वासाय शिखण्डिने धन्विने रथिने चैव यतये ब्रह्मचारिणे इत्येवमादिचरितैः स्तुतं तुभ्यं नमो नमः। देवदानव ऊचुः नमस्तुभ्यं विरूपाक्ष सर्वतोऽनन्तचक्षुषे नमः पिनाकहस्ताय वज्रहस्ताय धन्विने नमस्त्रिशूलहस्ताय दण्डहस्ताय धूर्जटे नमस्त्रैलोक्यनाथाय भूतग्रामशरीरिणे नमः सुरारिहन्त्रे च सोमाग्न्यर्काग्निचक्षुषे ब्रह्मणे चैव रुद्राय नमस्ते विष्णुरूपिणे ब्रह्मणे वेदरूपाय नमस्ते देवरूपिणे सांख्ययोगाय भूतानां नमस्ते संभवाय ते मन्मथाङ्गविनाशाय नमः कालक्षयङ्कर रङ्गसे देवदेवाय नमस्ते वसुरेतसे एकवीराय सर्वाय नमः पिङ्गकपर्दिने। उमाभर्त्रे नमस्तुभ्यं यज्ञत्रिपुरघातिनी शुद्धबोधप्रबुद्धाय मुक्तकैवल्यरूपिणे लोकत्रयविधात्रे च वर्णेन्द्राग्निरूपिणे ऋग्यजुसामवेदाय पुरुषायेश्वराय च अग्राय चैव चोग्राय विप्राय श्रुतिचक्षुषे रजसे चैव सत्त्वाय तमसे स्थितमितात्मने अनित्यनित्यभासाय नमो नित्यचरात्मने व्यक्ताय चैवाव्यक्ताय व्यक्ताव्यक्तात्मने नमः। भक्तानामार्तिनाशाय प्रियनारायणाय च उमाप्रियाय सर्वाय नन्दिवक्त्राञ्चिताय वै ऋतुमन्वन्तकल्पाय पक्षमासदिनात्मने नानारूपाय मुण्डाय वरूथपृथुदण्डिने नमः कपालहस्ताय दिग्वासाय शिखण्डिने धन्विने रथिने चैव यतये ब्रह्मचारिणे इत्येवमादिचरितैः स्तुतं तुभ्यं नमो नमः। देवदानव ऊचुः नमस्तुभ्यं विरूपाक्ष सर्वतोऽनन्तचक्षुषे नमः पिनाकहस्ताय वज्रहस्ताय धन्विने नमस्त्रिशूलहस्ताय दण्डहस्ताय धूर्जटे नमस्त्रैलोक्यनाथाय भूतग्रामशरीरिणे नमः सुरारिहन्त्रे च सोमाग्न्यर्काग्निचक्षुषे ब्रह्मणे चैव रुद्राय नमस्ते विष्णुरूपिणे ब्रह्मणे वेदरूपाय नमस्ते देवरूपिणे सांख्ययोगाय भूतानां नमस्ते सम्भवाय ते मन्मथाङ्गविनाशाय नमः कालक्षयङ्कर रंहसे देवदेवाय नमस्ते वसुरेतसे एकवीराय सर्वाय नमः पिङ्गकपर्दिने उमाभर्त्रे नमस्तुभ्यं यज्ञत्रिपुरघातिने शुद्धबोधप्रबुद्धाय मुक्तकैवल्यरूपिणे लोकत्रयविधात्रे च वर्णेन्द्राग्निरूपिणे ऋग्यजुसामवेदाय पुरुषायेश्वराय च अग्राय चैव चोग्राय विप्राय श्रुतिचक्षुषे रजसे चैव सत्त्वाय तमसे स्थितमितात्मने अनित्यनित्यभासाय नमो नित्यचरात्मने व्यक्ताय चैवाव्यक्ताय व्यक्ताव्यक्तात्मने नमः। भक्तानामार्तिनाशाय प्रियनारायणाय च उमाप्रियाय सर्वाय नन्दिवक्त्राञ्चिताय वै ऋतुमन्वन्तकल्पाय पक्षमासदिनात्मने नानारूपाय मुण्डाय वरूथपृथुदण्डिने नमः कपालहस्ताय दिग्वासाय शिखण्डिने धन्विने रथिने चैव यतये ब्रह्मचारिणे इत्येवमादिचरितैः स्तुतं तुभ्यं नमो नमः। देवदानव ऊचुः नमस्तुभ्यं विरूपाक्ष सर्वतोऽनन्तचक्षुषे नमः पिनाकहस्ताय वज्रहस्ताय धन्विने नमस्त्रिशूलहस्ताय दण्डहस्ताय धूर्जटे नमस्त्रैलोक्यनाथाय भूतग्रामशरीरिणे नमः सुरारिहन्त्रे च सोमाग्न्यर्काग्निचक्षुषे ब्रह्मणे चैव रुद्राय नमस्ते विष्णुरूपिणे ब्रह्मणे वेदरूपाय नमस्ते देवरूपिणे सांख्ययोगाय भूतानां नमस्ते सम्भवाय ते मन्मथाङ्गविनाशाय नमः कालक्षयङ्कर रंहसे देवदेवाय नमस्ते वसुरेतसे एकवीराय सर्वाय। नमः पिङ्गकपर्दिने उमाभर्त्रे नमस्तुभ्यं यज्ञत्रिपुरघातिने शुद्धबोधप्रबुद्धाय मुक्तकैवल्यरूपिणे लोकत्रयविधात्रे च वर्णेन्द्राग्निरूपिणे ऋग्यजुसामवेदाय पुरुषायेश्वराय च अग्राय चैव चोग्राय विप्राय श्रुतिचक्षुषे रजसे चैव सत्त्वाय तमसे स्थितमितात्मने अनित्यनित्यभासाय नमो नित्यचरात्मने व्यक्ताय चैवाव्यक्ताय व्यक्ताव्यक्तात्मने नमः भक्तानामार्तिनाशाय प्रियनारायणाय च उमाप्रियाय सर्वाय नन्दिवक्त्राञ्चिताय वै ऋतुमन्वन्तकल्पाय पक्षमासदिनात्मने नानारूपाय मुण्डाय वरूथपृथुदण्डिने नमः कपालहस्ताय दिग्वासाय शिखण्डिने धन्विने रथिने चैव यतये ब्रह्मचारिणे इत्येवमादिचरितैः स्तुतं तुभ्यं नमो नमः।